अथ एकोनविंशः सर्गः। विश्वामित्रवाक्यं तच्छ्रुत्वा राजसिंहस्य वाक्यमद्भुतविस्तरं हृष्टरोमा महातेजा विश्वामित्रोऽभ्यभाषत। सदृशं राजशार्दूला तवैतद्भुवि नान्यथा महावंशप्रसूतस्य वसिष्ठव्यपदेशिनः। यत्तु मे हृद्गतं वाक्यं तस्य कार्यस्य निश्चयं कुरुष्व राजशार्दूला भव सत्यप्रतिश्रुतश्रवाः। अहं नियममातिष्ठे सिद्ध्यर्थं पुरुषशभ। तस्य विघ्नकरौ दौत्वो राक्षसौ कामरूपिणौ व्रते मे बहुशश्चीर्णे समाप्त्यां राक्षसाविमौ मारीचश्चासुबाहुश्च वीर्यवन्तौ सुशिक्षितौ समां सारथिरौघेन वेदिं तामभ्यवर्षयताम् अवधूते तथा भूते तस्मिन् नियमनिश्चये कृतश्रमो निरुत्साहस्तस्माद्देशादपक्रमे न च मे क्रोधमुत्सृष्टं मत्सृष्टं बुद्धिर्भवति पार्थिव। तथा भूता हि सा चर्या न शापस्तत्र मुच्यते। तत्पुत्रं राजशार्दूला रामं सत्यपराक्रमं काकपक्षधरं शूरं ज्येष्ठं मे दातुमर्हसि। शक्तो ह्येषा मया गुप्तो दिव्येन स्वेन तेजसा राक्षसा ये विकर्तारास्तेषामपि विनाशने श्रेयश्चास्यै प्रदास्यामि बहुरूपं न संशयः। त्रयाणामपि लोकानां येन ख्यातिं गमिष्यति न च तौ राममासाद्य शक्तौ स्थातुं कथञ्चन न च तौ राघवादन्यो हन्तुमुत्सहते पुमान्। वीर्योत्सिक्तौ हि तौ पापौ कालपाशावशं गतौ रामस्य राजशार्दूला न पर्याप्तौ महात्मनः न च पुत्रगतं स्नेहं कर्तुमर्हसि पार्थव। अहं ते प्रतिजानामि हतौ तौ विद्धि राक्षसौ अहं वेद्मि महात्मानं रामं सत्यपराक्रमं वसिष्ठोऽपि महातेजा ये चे मे तपसि स्थिताः यदि ते धर्मलाभं च यशश्च परमं भुवि स्थिरमिच्छसि राजेन्द्र रामं मे दातुमर्हसि। यद्यभ्योऽनुज्ञां काकुत्स्था ददते तव मन्त्रिणः वसिष्ठप्रमुखाः सर्वे ततो रामं विसर्जय अभिप्रेतमसंसक्तम् आत्मजं दातुमर्हसि। दशरात्रं हि यज्ञस्य रामं राजीवलोचनं नात्यति कालो यज्ञस्य यथायं मम राघव। तथा कुरुष्व भद्रन्ते मा च शोके मनः कृताः इत्येवमुक्त्वा धर्मात्मा धर्मार्थसहितं वचः। वीररामा महातेजा विश्वामित्रो महामुनिः स तन्निशम्य राजेन्द्रो विश्वामित्रवचः शुभं शोकेन महताविष्टश्चचाला च मुमोचः। लब्धसंज्ञस्तथोताय व्यशीदत भयान्वितः इति हृदयमनोविदारणं मुनिवचनं तदतीव शुश्रुवान्। नरपतिरगमन् महान् महात्मा व्यथितमनः प्रचचालच्चासनात् इति हृदयमनोविदारणं मुनिवचनं तदतीव शुश्रुवान्। नरपतिरगमन् महान् महात्मा यथितमनः प्रचचालच्चासनात्। ओम तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकां संहितायां बालकाण्डे विश्वामित्रवाक्यं नाम एकोनविंशः सर्गः। अथ विंशः सर्गः। दशरथवाक्यं तच्छ्रुत्वा राजशार्दूलो विश्वामित्रस्य भाषितं मुहूर्तमिव निस्सङ्गः संज्ञवानिदमब्रवीत्। ऊनषोडशवर्षो मे रामो राजीवलोचनः न युद्धायोग्यतामस्य पश्यामि सह राक्षसैः। इयमक्षौहिणी पूर्णा यस्याहं पतिरीश्वरः अनया संवृतो गत्वा योद्धाहं तैर्निशाचरैः। इमे शूराश्च विक्रान्ता भृत्या मेऽस्त्रविशारदाः योग्या रक्षो गणैर्योद्धं
न रामं नेतुमर्हसि अहमेवाधनुष्पाणि गोप्ता समरमूर्धनि यावत् प्राणान् धरिष्यामि तावद्योत्स्ये निशाचरैः निर्विघ्ना व्रतचर्या सा भविष्यति सुरक्षिता अहं तत्रागमिष्यामि न रामं नेतुमर्हसि बालो ह्यकृतविद्यश्च न चावेत्ति बलाबलं न चास्त्राबलसंयोक्तो न चायुद्धविशारदः न चासौ रक्षसां योग्यः कूटयुद्धाहिते ध्रुवम् विप्रयुक्तो हि रामेण मुहूर्तामपि नोत्सहे जीवितं मुनिशार्दूल न रामं नेतुमर्हसि यदि वा राघवं ब्रह्मन् नेतुमिच्छसि सुव्रता चतुरङ्गसमायुक्तं मया च सहतं नय 60 वर्षसहस्राणि जातस्य मम कौशिक दुःखेनोत्पादितश्चायं न रामं नेतुमर्हसि चतुर्नामात्मजानां हि प्रीतिः परमिका मम ज्येष्ठं धर्मप्रधानं च न रामं नेतुमर्हसि किं वीर्या राक्षसास्ते च कस्या पुत्राश्च के च ते कथं प्रमाणः के चैतान् रक्षन्ति मुनिपुङ्गव कथं च प्रतिकर्तव्यं तेषां रामेण रक्षसाम् मामकैर्वा बलैर्ब्रह्मन् मया वा कूटयोधिनां सर्वं मेषं स भगवन् कथं तेषां मया रणे स्थातव्यं दुष्टभावानां वीर्योत्सिक्ता हि राक्षसाः तस्य तद्वचनं श्रुत्वा विश्वामित्रोऽभ्यभाषत पौलस्त्यं वंशप्रभवो रावणो नाम राक्षसः स ब्रह्मणा दत्तवरस्त्रैलोक्यं बाधते भृशं महाबलो महावीर्यो राक्षसैर्बहुभिर्वृतः श्रूयते हि महावीर्यो रावणो राक्षसाधिपाः साक्षाद्वैश्रवणभ्राता पुत्रो विश्रवसो मुनेः यदा स्वयं न यज्ञस्य विघ्नकर्ता महाबलः तेन सञ्चोदितौ दौतो राक्षसौ सुमहाबलौ मारीचश्च सुबाहुश्च यज्ञविघ्नं करिष्यतः इत्युक्तो मुनिना तेन राजोवाच मुनिं तदा न हि शक्तोऽस्मि सङ्ग्रामे स्थातुं तस्य दुरात्मनः सत्वं प्रसादं धर्मज्ञा कुरुष्व मम पुत्रके मम चैवाल्पभाग्यस्य दैवतं हि भवान् गुरुः देवदानवगन्धर्वा यक्षापतकपन्नगाः न शक्ता रावणं सोढुं किं पुनर्मानवायुधि स हि वीर्यवतां वीर्यं मादत्ते युधि राक्षसः तेन चाहं न शक्नोमि संयोद्धुं तस्य वा बलैः सबलो वा मुनिश्रेष्ठा सहितो वा ममात्मजैः कथामप्यपरप्रख्यं सङ्ग्रामाणमकोविदम् बालं मे तनयं ब्रह्मन्नैवाब्दास्यामि पुत्रकम् अथा कालोपमौ युद्धे सुतौ सन्दोपसन्दयोः यज्ञविघ्नाकरौ तौ तेनैवा दास्यामि पुत्रकं तयोरन्यतरेणाहं योद्धास्यां सुहृद्गणः इति नरपतिजल्पनाद्विजतेन्द्रं कुशिकसुतं सुमहान् विवेशमन्युः सुहृदैव मुखेऽग्निराज्यसिक्तः समाभवज्ज्वलितो महर्षिवह्निः इति नरपतिजल्पनाद्विजेन्द्रं कुशिकसुतं सुमहान् विवेशमन्युः सुहृदैव मुखेऽग्निराज्यसिक्तः समभवज्ज्वलितो महर्षिवह्निः तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे दशरथवाक्यं नाम 20 सर्गः।